हरि ओं सर्वेषां स्वागतं। वयं श्री अरविन्दस्य दि मदर् इति आङ्ग्लपुस्तकस्य संस्कृत अनुवादं परिशीलयन्तः स्मः। प्रायः तस्य पुस्तकस्य अन्ते इत्युक्ते अन्तिमपुटाः तत्र इदानीं प्रचलन्ति। विषयः अपि वयं तस्याः शक्तयः इति पूर्वं पठितवन्तः। इतोपि तेषाम् अवगमनं कथम् इति अपि वयं पठितवन्तः। तत्र तासां शक्तीनाम् अवगमनम्। इदानीम् अवगमनेन अस्माभिः बहु तत्र जागरूकता भवितव्यम् अस्माभिः इति तत्र सतर्क इति वदन्ति किल, तथा तत्र अत्यन्त अत्र दोषः वा प्रमादः वा भवितुमर्हति। अतः अवगमने कथं भवेत् इति अपि सूचयन्ति। अत्र तस्याः अवगमने वयं सावधानाः भवन्तः इति। भगवतीं श्रीमातरं निज क्षुद्र पार्थिवमनसा अवबोद्धुं परीक्षितुं च मा चेष्टध्वम्। तत्र प्रयत्नं न कुर्वन्तु। तत्र यतोहि भवतां क्षुद्रमनः स्वक्षेत्रम् अतिक्रम्य इत्युक्ते स्वक्षेत्रातिग वस्तूनि अपि स्वप्रमाप प्रतिमानां स्वीय संकुचित तर्क वितर्काणां स्खलनशील संस्काराणां निजा अगाध समुद्धत अज्ञानस्य स्वकीय सुतुच्छ स्वात्मविश्वासी ज्ञानस्य च वशम् आनेतुं कामयते। तत्र किमर्थम् इत्युक्ते प्रतिमानना भवितुम् अर्हति। अतः तस्मिन् न भवितव्यम् इति। स्वस्य अर्धप्रकाशित अन्धकारस्य कारागारे बन्दीभूतं मानुषं मनः भागवतशक्तेः पदक्रमाणां बहुमुखी स्वतन्त्रगतिम् अवबोद्धुं न समर्थम्। तस्याः दृष्टेः क्रियायाः च क्षिप्रता जटिलता च मनसः प्रस्खलत् बोधशक्तिम् अतिक्रामतः। एतत् द्वयमपि प्रस्खलनं वा तत्र बोधशक्तेः तत्र अल्पता वा भवितुम् अर्हति इत्यपि सूचयति। अतः तत् अतिक्रम्य अस्माकं मनः तत्र तद्विषये शोचितुं वा विचारं कर्तुं वा न शक्नोति। मनसः गतेः मापेन तस्याः गतेः मापनम् असम्भवम्। श्रीमातुः अनेक विभिन्न व्यक्तित्वेषु जायमानं द्रुत परिवर्तनं तया कृतं लयनिर्माणं लयभङ्गविधानं च स्वगतेः तीव्रीकरणं मन्दीकरणं च नानाजनानां समस्या समाधानाय विविध विधीनाम् अवलम्बनं साम्प्रतम् अस्याः ततश्च कस्याश्चित् अपरस्याः सरणेः स्वीकरणं परिहरणं तयोः समाहरणं, तयोः इत्युक्ते स्वीकरणस्य परिहरणस्यापि समाहरणं च येभिः तदीयव्यापारैः विमूढं मनः अविद्यायाः
अतिगहनावर्तमध्यात् तत्र अतिगहनं तत्र अतिगहनतया विद्यमानात् परमज्योतिः प्रति चक्राकारं सवेगं च समूर्ध्वं प्रायन्तीं तत्र प्रयान्तीं पराशक्तेः पद्धतिम् अवबोद्धुं न पारयिष्यति न शक्नोति इति। अतः वरम् इदं यत् भवन्तः स्व आत्मानं तां प्रति उन्मीलयत चैत्यप्रकृत्या ताम् अनुभूय चैत्यदृष्ट्या तां साक्षात्कृत्य संतृप्ताः भवन्तु। यतो हि केवलं चैत्यप्रकृतिः चैत्यदृष्टिः च दिव्यसत्यस्य आह्वानं प्रति सरलं साक्षात् च उत्तरं प्रदत्तः भवति। तदा श्रीमाता स्वयमेव भवतां मनः हृदयं प्राणं देहचैतन्यं च तत्तत् चैत्यतत्त्वैः उद्भासयिष्यति। इतोपि किम् आवश्यकम् अस्माकं स्वीयस्वभावं स्वपद्धतिः च अपि प्रकाशयिष्यति तेषां पुरतः। अत्र एतत् अस्माभिः एवम् अवगन्तव्यं। त्वरया अस्माकं मनसि ये भावनाः भवन्ति तत्र तैः तत्र भावनैः ओहो एषा श्रीमातुः आलोचना अथवा एषः श्रीमातुः विचारः स्यात्, सा एवं वदन्ती स्यात् इति निर्णयं कदाचित् वयं कुर्मः, किन्तु तथा न भवितव्यं, न करणीयम् इति अपि जागरूकाः भवन्तु तस्याः शक्तेः अवगमनेन। किमर्थम् एवं वदन्ति? यथा वयम् अवगच्छामः तथा एव वयं सा एव तस्याः शक्तिः इति विश्वसीमः। अतः तत्र जागरूकता अत्यन्त अपेक्ष्यते इति अपि अत्र श्री अरविन्दः अस्मान् सूचयति। इत्युक्ते अत्र अस्माकं तत् जागरणम् इति वदन्ति किल, एवेकेन् स्पष्टता भवेत् इति। अतः अवगच्छामः, अनुसरामः।